नित्यपृष्ठान्तरीषिणे ईश्वरीं सर्वभूतनां त्वामुपश्रिय अळसुगङ्गा विश्वदेवः कांसुगङ्गा विश्वदेवा बन्धस्वः नागशपुत्राण सुतमातृपितामहे प्रपितामहिना रहसदासिना सते गन्धस्वः चित्रदासिना सते गन्धस्वः गुणिदासिना सते गन्धस्वः पुष्पकृत्वा पुष्पेश्वर लक्ष्मी लक्ष्मी च वसति पुष्करे लक्ष्मी च वसति सौम्य सौमन सदास्मे राहसदासी पत्रपौरी पुरुषं स्वाहा चित्रदासी पत्रपौरी पुरुषं स्वाहा गुणिदासिना पत्रवृन्द पुरुषं स्वाहा धूपं कृत्वा वनस्पतिरसुदित्य गन्धाढ्यसु मनः आग्रे सर्वधूपानां धूपयं प्रत्यगृह्यतां कालसुगङ्गा विश्वदेवः धूपस्वाहा कामसुगङ्गा विश्वदेवः धूपस्वाहा तद् मातृपितामही पितामहिना एतद् धूपस्वाहा तथा हटे धूप काहीँ त बुढाको तुले मातरः लुप्तपिण्डोदक क्रियाः एषं विघ्न भागेभ्यः पिण्डोपरिकुशाग्रे उदकं नमः जगदगदेभ्यो नमः दशद मातरः रहसदाशीषपिण्डं नमः पिण्डोपरिकुशा उदकं नमः ले भगवतस्मै स्वरः तस्य पिताविना चित्रदासिना पिण्डं स्मरः पिण्डोपरिकुशा उदकं नमः ले भगवतस्मै स्वरः गुणिदासिना पिण्डं स्मरः पिण्डोपरिकुशाग्रे उदकं नमः अङ्ग्ले भगवतस्मै स्वरः शरण सर्वलोकानां लज्जया लक्ष्मणवरात् शुभेशदा नमस्त्र वस्त्र शान्ति प्रचमे पिण्डपरि वस्त्रं सदनादे कुशलतरुन्देश्वरवोह यदे वैदेव देवाश्च मातृप्रः मातृसे गन्धपुष्पाः मातृपितामहे पितामहिना राहसासि पिण्डे गन्धपुष्पं स्वाहा चित्रस्य पिण्डे गन्धपुष्पं स्वाहा गुणिदास्य पिण्डे गन्धपुष्पं स्वाहा धूपं निया नाइ बेरा निया नाइ बेरा धूपं कृत्वा एते देवश्च मातृपुनः मातृधूपः यशोदमातरः रहसदासी पिण्डमे गुगुलो धूप स्वाहा चित्रदासी पिण्डमे गुगुलो धूप स्वाहा गुणिदासी पिण्डमे गुगुलो धूप स्वाहा ततः जल तुलसीं कृत्वा आधतं मातृवासः कुमारं पुष्करः अद्य।